ॐ हर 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 महादेव कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसंतं हृदयारविन्दे भवं भवानी सहितं नमामि आरार्तिक्यं समर्पयामि जले शीतलीकरणं पुष्पे देवादिवन्दनं स्वात्मादिवन्दनम् आरोग्यादिवन्दनं यतो जता समीयते ततो नो गुरुर्नः गुरुदेवो भिन्नः पशुभ्यः आरार्तिक्यं समर्पयामि आरार्तिक्यं प्रक्षाल्यास्ति पुष्पाञ्जलिः ॐ जनेन जनमय जन्त देवास्तानि धर्माणि प्रथमान्यासन्ना देहनागं महिमानः सजन्त पूर्वीशाद्याः सन्ति देवाः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर ॐ प्राणपुरुषोत्तमाय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिण पदे पदे नमः सर्वहितार्थाय जगदाधार हेतवे साष्टाङ्गोऽयं प्रणामस्तु प्रयत्नेन मया कृता ओम कर चरण कृतं वा